एदि ॐ यतो यतः समीहसे ततो नो अभयं कुरुः शन्नः कुरु प्रजाभ्यो भयं न पशुभ्यः सुशान्त्रिकर्जगदीश्वरः हरि ॐ अहं श्रीमन्महागणाधिपतये नमः श्रीमन्लक्ष्मीनारायणाभ्यां नमः श्री उमामहेश्वराभ्यां नमः श्रीमातृपितृचरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम सिद्धिबुद्धिसहिताय श्रीरिद्धिसिद्धिसहिताय श्रीमन्महागणाधिपतये नमः इष्टदेव गुणेश्वराय नमः छं क्षेत्रपालाय नमः मावालात्रिपुरसुन्दरेकेभ्यो नमो नमः आकाशायभ्यो नमः पातालायभ्यो नमः पूर्वायभ्यो नमः पश्चिमायभ्यो नमः उत्तरायभ्यो नमः दक्षिणायभ्यो नमो नमः दशदिशेभ्यो नमो नमः चतुर्धामाय नमः श्रीभद्रविशालाय नमः केदारनाथाय नमः गंगोत्री नमः यमुनोत्री नमो नमः ओम हरिं आपदां पापहरतारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः हरि ओम कृष्णं नारायणं वन्दे कृष्णं वन्दे ब्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे वृथासुतं जय जय श्री राधारमण जय जय नवलकिशोर जय गोपी चितचोर प्रभो जय जय माखन चोर कृष्ण त्वदीय पद पंकज पंजरान्तम् अद्येव विशतु मे मानस राजहंसः प्राण प्रयाण समये कफवात पित्ते कंठावरोधन विधौ स्मरणं कुतस्ते वरः पीणं नटवर वपुः कर्णयोः कर्णिकारं बिभ्रदवाशः कर्णककपिशं वैजयन्तीं च मालाम् रन्ध्रान् वेणोरदरसुदया पूरयन् गोपवृन्दः बृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः अहो वकीयं स्तनकालकोटं जिङ्घासयापाय यदप्यसाधवी लेभेन् गतिं धात्रयुचितां ततोऽन्यं कं वा दयालो शरणं व्रजं कं वा दयालो शरणं व्रजं हरि ओं नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेतः कृष्णं नारायणं वन्दे ब्रजप्रियं कृष्णं द्वैपायनं कृष्णं वन्दे वृधाश्रुतं ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्जिनुतं शरण्यं भृत्यार्तिहं प्रणतपाल भवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम् ॐ सहस्रशीर्षा पूरुखः सहस्राक्षः सहस्रपात् स भूमि गुं सर्वत् सपृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानश्च महिमातो जायाश्च पूरुखः पादोश विश्वा भूतानि त्रिपादशामृतं दिवे त्रिपादोर्धवौतेत पुरुखः पादोस्येहा भवत पुनः ततो व्यसंविक्रामत शासनानसने अभि ततो विराड जायत विराजो अधिपूरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद् ज्ञात सरहुतः संवृतं प्रकदाजं पशोस्ताश्चक्रे वायव्यानारण्याग्राम्याशे तस्माद् ज्ञात सरहुतरिचः सामानि जगिरे छन्दागुंषि जगिरे तस्माद् जुस्तस्माद् जायत तस्मादस्वा अजायन्त एके चोभयादतः गावो हजगिरे तस्मात् अस्मा जाता अजावयः तं यज्ञं बर्हिषि प्रोक्षन् पुरुखं जातं ग्रतः
तेन देवा अयजन्त साध्या ऋषयश्च ये यत् पुरुखं व्यदधुः कतिधा व्यकल्पयन्नः मुखं किं शासीत् किं बाहो किमोरो पादो उच्येते ब्राह्मणोषमुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्य पद्भ्याङ्गुं शूद्रो अजायतः चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायतः श्रोत्राद्वाश्य प्राणस्य मुखारदग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णौ द्योः संवर्तत पद्भ्यां भूमिदृशसूत्रा तथा लोकाम् अकल्पयन् यत पुरुखेण हविखादीव यज्ञमतनवसन्तोष्याशीदाज्मगिरिस्मिद्दमस्तरद्भवे सप्ताशासनपरिदयस्त्रिः सप्तसमिधाः कृताः देवा यद्यं तन्माना अवदन्नन् पुरुखं पशुं जग्नेन जगमे जन्त देवास्तानि धर्माणि प्रथमान्यासन्नः ते हनाकं महिमानः सचन्त्र्यत्र पूर्वे साध्याः सन्ति देवाः।